श्रीमद्भगवद्गीता अथ पञ्चदशोऽध्यायः पुरुषोत्तमयोगः। श्रीभगवानुवाच ऊर्ध्वमूलमधः शाखम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेगवित्। अधश्चोर्ध्वं प्रसृतास्तस्य शाखा गुणप्रवृद्धा विषयप्रबाला। अधश्च मूल्यानि अनुसन्ततानि कर्माणि मनुष्यलोके न रूपमस्येह तथोपलभ्यते नातो न चादिर्न च सम्प्रतिष्ठा। अश्वत्थमेनं सुविरूढमूलम् अशङ्गशस्त्रेण दृढेन चित्वा ततः पदं तत्परिमार्गितव्यम् यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्येत् यतः प्रवृत्तस्पृशिता पुराणी। निर्माणमोहादिदसङ्गदोष अध्यात्मनित्या विनिवृद्धकामा द्वन्द्वैर्विमुक्ता सुखदुःखसंज्ञै गच्छन्त्यमूढाः पदमव्ययं तत् न तद्भासयते सूर्यो न च शाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम। ममैवांशो जीवलोके जीवभूतः सनातनः। मनुष्यष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यदवाप्नोति यच्चाभृत्क्रामतीश्वरः। गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात् श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चाय विषयानुपसेवते। उत्क्रामन्तं स्थितं वापि पुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः। यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यतन्तो बृहदात्मानः नैनं पश्यन्ति चेतसः। तदादित्यदुदं तेजः जगद्भासयतेऽखिलं यद्यन्नमसि यच्चाग्नौ तत्तेजो विद्धि मामकम्। कामाविश्यतभूतानि धारयाम्यहमूढस पुष्णामि चौषधी सर्वा सोमो भूत्वा रसात्मकः। अहं वैश्वानरो भूत्वा प्राणिमां गेहमाश्रितः प्राणान् पानसमायुक्तः प्रचाम्नं चतुर्विधं सर्वस्यदाहं हृदि सन्निविष्टो मत्तः स्मृतिज्ञानमपोहलं च एजश्च चर्ममहमेव वेद्यो वेदान्तकृद्मैव विदेव चाहं। द्वारिमौ पुरुषौ लोके क्षरश्चाक्षर एव च क्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते। उत्तमः पुरुषस्त्वन्यः परमात्मैकदात् कृतः यो लोकत्रयमाविश्य विवर्तव्य ईश्वरः यस्माक्षरपदीतोऽहम् अक्षरादपि चोत्तमः ततोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तमः। मामेव न सम्मूढः जानातिपुरुषोत्तमं स सर्वविद्भजति मां सर्वभारेण भारत। इति गुह्यं शास्त्रम् इदमुक्तं मृगानघ एतद्बुद्ध्वा बुद्धिमां च कृतकृत्यश्च भारत। ॐ तत्सदिति इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमयोगो नाम पञ्चदशोऽध्यायः। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं।